ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां लिङ्गपदशक्यतावच्छेदकं विषयिताविशेषः भवति इति तृतीयः पक्षः अस्माभिः दृष्टः आसीत्। अतिप्रसक्तं व्यापारत्वं लिङ्गपदशक्यताविच्छेदकमिति प्रथमः। अनतिप्रसक्तम् अखण्डोपाधिरूपं व्यापारत्वं लिङ्गपदशक्यताविच्छेदकमिति द्वितीयः पक्षः। विषयिताविशेषः लिङ्गपदशक्यतावच्छेदकः भवति इति तृतीयः पक्षः। तत् तात्पर्यज्ञानं शाब्दबोधं प्रति कारणमिति मतनिर्वाहार्थमपि विषयिताविशेषः कल्पनीयः एव इत्यादिकम् उक्तम्। इदानीं तत्रैव तस्मिन्नेव पक्षे विशेषतः विचारः क्रियते। इयं या विषयिता स्वीकृता अस्ति सा इच्छासाधारणी इत्यपि वक्तव्यं भवति। तत्काले एव एककार्यकारणभावः वक्तुं शक्यते इति पूर्वमस्माभिर्दृष्टम्। विषयिताविशेषस्यैव अनुगतव्यवहारात् उभयसाधारणत्वमङ्गीकृत्य इत्येवम्। अतः लौकिकवैदिकसाधारण्येन विषयिताविशेषः स्वीक्रियते इति। अतः तादृश इच्छासाधारणी या विषयिता सा शब्दधर्मः इति यदि पक्षः आद्रियते अत्र अयमत्र प्रवर्ततामिति इच्छा इति न विषयितात्वेन विषयिता कल्पनीयः एव अस्ति शब्दे इत्येवं शब्दवृत्तिधर्मे विषयिताविशेषः कल्पनीयः एव अस्ति तथा एव भवतु इत्यादिकं किञ्चित् पूर्वमुक्तमासीत्। अत्र उच्यते यदि तु निरुक्तविषयिताविशेषस्य इच्छात्वव्याप्यत्वमेव इत्याग्रहः तदा वैदिकलिङ्गादिनिष्ठव्यापारस्य अपि इच्छारूपत्वे न काचित् क्षतिः। पूर्वं किमुक्तम् अलौकिके धर्मे शब्दवृत्त्यलौकिके धर्मे विषयिताविशेषः अस्ति इत्येवम् उक्तमासीत्। शब्दवृत्ति अलौकिकधर्मः विषयिता विशेषवान् इत्येवं। यथा लोके तु प्रवर्तक इच्छायां विषयिता विशेषः आसीत् तद्वदत्रापि अलौकिके धर्मे विषयिता विशेषः अस्ति परन्तु एवं निरूपयितुं न शक्यते। भवद्भिस्तु तात्पर्यज्ञानकाले इच्छा सामान्य इति विषयिता सामान्यमिति ग्राह्यं। यतोहि तत्र आकारः भिद्यते अयमत्र अस्मात् पदात् अयमर्थो बोद्धव्यः इति इत्येवम् आकारकप्रयोजिकविषयिता भवति। परन्तु वैदिकस्थले नियमेन अन्यादृशी विषयिता भवति इति स्थितिः। अन्यादृशी विषयिता इत्यनेन तत्र अयमत्र प्रवर्ततामित्याकारिकविषयिता भवति प्रवर्तनास्थले। इति विषयितयोः ईषत् भेदः अस्ति अत्र। यद्यपि विषयितयोः भेदो नाम तत्र एतादृश अनुगत किम् उच्यते तात्पर्यज्ञानं प्रति तात्पर्यज्ञानसम्बन्धित्वेन विद्यमाना विषयिता अन्यादृशी एवञ्च प्रवर्तनायां विद्यमानविषयिता अन्यादृशी इति किञ्चित् वक्तव्यम्। तावतापि तद् उभयमपि एवम् एकविधं स्वीक्रियताम्। एवं प्रवर्तनायां विद्यमानविषयिता अयमत्र अस्मात् पदात् अयमर्थो बोद्धव्यः इत्याकारप्रयोजिकविषयिता इत्येवं द्वयमत्र ईषत् ग्राह्यं भवति। तादृशद्वयोः ग्रहः कर्तव्यः भवति। परन्तु इयं विषयिता द्वयमपि इच्छायामेव वर्तते इति लोके दृष्टम्। तर्हि यत्र यत्र एतादृशी विषयिता तत्र नियमेन इच्छात्वं दृष्टमस्ति। तथा लोके गामानय इत्युक्तं चेत् तादृशविषयिता विशेषः इच्छायामस्ति प्रवर्तनायां वर्तते। गवानयने अस्य प्रवृत्तिर्भवतु इत्येवम्। अनन्तरं तत्र इच्छात्वमप्यस्ति। अनन्तरम् अस्मात् पदात् अयमर्थः बोद्धव्यः इति इच्छायामपि तात्पर्यम् इति यदुच्यते तत्रापि लौकिकस्थले विषयिता विशेषः अस्ति। तत्रापि एतद्वर्तते नाम इच्छात्वमस्ति इति। अतः यत्र यत्र विषयिता विशेषः एतादृशविषयिता विशेषः
अस्मात् पदादयमर्थो बोद्धव्यः आकारप्रयोजिका विषयिता वा भवतु, अयमत्र प्रवर्ततामित्याकारप्रयोजिका विषयिता वा भवतु, लोके यत्र यत्र दृष्टा अस्ति तत्र सर्वत्रापि इच्छात्वं दृष्टमस्ति। तर्हि इदानीं युष्माभिः सा विषयिता अत्र शब्दे कल्प्यते, शब्दवृत्ति अलौकिके धर्मे कल्प्यते चेत्, शब्दवृत्ति अलौकिके धर्मे विषयिता विशेषः यदि युष्माभिः स्वीक्रियते चेत् तत्र इच्छात्वं नास्ति। अतः भूयो दर्शनेन अवधारिताया व्याप्तिः सा भज्येत इत्येव। यदि तु तदेव तदेव इदानीम् आशङ्क्यते, निरुक्तविषयिता विशेषस्य इच्छात्वव्याप्यत्वमेव इत्याग्रहः। लोके तथा दृष्टम्। निरुक्तविषयिता विशेषः अस्माभिः आकारद्वयं दृष्टमस्ति। अस्मात् पदात् अयमर्थो बोद्धव्यः, अयमत्र प्रवर्ततामित्येवम्। तादृश प्रयोजकविषयिता विशेषः यः वर्तते तत्र इच्छात्वव्याप्यत्वमेव अस्ति इति दृष्टमस्ति लोके। क्वचिदपि व्यभिचारः नास्ति, इच्छात्वव्याप्यत्वमेव अस्ति इत्याग्रहः। तदा वैदिकलिङ्गादिनिष्ठव्यापारस्यापि इच्छारूपत्वेन काचित् क्षतिः। अस्तु, तर्हि तदनुरोधेन भवता किं शेषाधेशितमस्ति? मया तु इदानीम् अलौकिके धर्मे विषयिताविशेषः अस्ति इत्युच्यते। तर्हि अलौकिकधर्मस्य तादृशविषयिताविशेषवत्वमस्ति, नाम व्याप्यवत्वमस्ति इति कृत्वा व्यापक इच्छात्ववत्वमप्यपेक्षते इति भवता उच्यते वा चेत् भवतु, तथा भवतु इत्युच्यते इति समाधानं दीयते। तदा वैदिकलिङ्गादिनिष्ठव्यापारस्य, वैदिकलिङ्गादिनिष्ठः यः अलौकिकव्यापारः तस्यापि इच्छारूपत्वम् अहं स्वीकरोमि। श्रमः कः? इच्छारूपत्वेन काचित् क्षतिः। भवतां तथा आग्रहः अस्ति, इच्छात्वव्याप्यत्वमित्याग्रहः अस्ति, तर्हि अलौकिकधर्मस्यापि इच्छारूपत्वम् अहं स्वीकरोमि। यतोहि तथा आकारः मया वक्तव्यः भवति। कीदृशः आकारः? अयमत्र प्रवर्ततामित्याकारः अत्र निरूपणीयो भवति। किञ्च अस्मात् पदात् अयमर्थो बोद्धव्यः इत्यप्याकारः स्थलविशेषे निरूपणीयो भवति। अतः इच्छारूपत्वम् अहं स्वीकरोमि, श्रमः नास्ति इत्येव। तेन भवदुक्ता व्याप्तिः घटते एव। विषयिताविशेषः अत्र अस्ति, अलौकिके धर्मे अस्ति, तत्र इच्छात्वमप्यस्ति। इच्छात्वस्य यद्व्यापकत्वं तन्न भग्नम् इत्यभिप्रायः। अतः तस्य इच्छारूपत्वेन काचित् क्षतिः न भोः। यदि भवता अलौकिकधर्मे यदि इच्छात्वं स्वीक्रियते, तर्हि इच्छा नाम कश्चन गुणः, शब्दोऽपि कश्चन गुणः, तर्हि इदानीं इयं या इच्छा भवता उच्यमाना, नाम अलौकिकधर्मः इच्छारूपः इति उच्यमानः अस्ति, अयम् अलौकिकधर्मः शब्दे वर्तते, तर्हि इच्छापि शब्दे वर्तते इति अङ्गीकार्यं। तथा सति गुणे गुणस्तु नाङ्गीक्रियते। इदं भवता कथमेवं निरूप्यते इति जिज्ञासायमुच्यते। गुणे गुण अनङ्गीकारस्य निर्युक्तिकत्वेन अश्रद्धेयत्वात्। गुणे गुणः नाङ्गीक्रियते इति अत्र युक्तिर्न कापि वर्तते। अतः युक्त्यभावात् अयं पक्षः अस्माभिर्न स्वीक्रियते इति सामान्यतः उत्तरम्। किमर्थं न स्वीक्रियते इति चेत्, इदानीं तर्कसङ्ग्रहः पङ्क्तौ एव रूपरसगन्धस्पर्श इत्येव उक्त्वा इति 24 इत्युक्तं। तत्रापि 24 प्रयोगः कृतः गुणेषु। पञ्चकर्माणि, तत्रापि कर्मस्वपि सङ्ख्याशब्दप्रयोगः तैरेव कृतः अस्ति। नाम तैरेव कृतः इत्याद्यपेक्षया लोके तावत् अन्यत्रापि सङ्ख्यायाः प्रयोगो दृश्यते। तादृशप्रयोगस्य भाक्तत्वसम्पादनं क्रियते तैः। अपेक्षाबुद्धिविशेषविषयत्वं 24त्वं च पञ्चकर्माणि इत्यत्र पञ्चत्वं नाम अपेक्षाबुद्धिविशेषविषयत्वम् इत्येवं किञ्चित् तत्र व्यवस्थाप्यते। एतादृशगौणत्वकल्पनं किमर्थं? मुख्यत्वमेव भवतु। तो हि सर्वत्र इदानीं सङ्ख्यायाः निरूपणं तु कर्तुं शक्यते, सङ्ख्यारूपस्य गुणस्य निरूपणं कर्तुं शक्यते। सङ्ख्यायामपि इदमेकम् अपरम् इत्यादि प्रयोगः भवति, तर्हि तत्रापि गुणः स्वीकर्तुं शक्यते। तर्हि गुणे गुणः अङ्गीक्रियते चेत् दोषो नास्ति इत्येवम्।
श्रमः कः भवति तर्हि गुणे गुणस्य उत्पादकः नीले नीलोत्पत्तिः स्यात् इत्यादि श्रमः नीले नीलोत्पत्तिः स्यात् तत्र एवं स्वाश्रय तत्र नीलोत्पादनार्थं स्वसमवायसमवेतत्वसम्बन्धेन एतत् कारणम् अवयववृत्ति गुणः तत्र अपेक्षते इत्यादि यः निर्बन्धः अस्ति नाम कपाले विद्यमानं रूपं स्वसमवायसमवेतत्वसम्बन्धेन घटे स्थित्वा समवायसम्बन्धेन रूपमुत्पादयति इति स्वीक्रियते तत्र वयं किम् इदानीं गुणे गुणः अङ्गीक्रियते चेत् रूपेऽपि रूपान्तरोत्पत्तिः स्यात् इत्येवं वारणीयम् उत्पादकः गुणः स्वसमवायि समवेत द्रव्यत्वसम्बन्धेन अत्र स्थित्वा को स्थित्वा कारणे स्थित्वा समवायेन रूपमुत्पादयति इति वदामः यद् रूपं घटे विद्यमानं रूपं यद्यपि स्वसमवायि समवेतत्वसम्बन्धेन स्वस्मिन् स्थित्वा समवायेन रूपम् उत्पादयति इति यद् आपादनं तत् पूर्वं भवता एव निरूपयितुं शक्यते स्म परन्तु इदानीम् अस्माभिर्द्रव्यत्वं निवेशितम् अतः स्वसमवायि समवेतद्रव्यत्वसम्बन्धेन घटे विद्यमानं रूपं पुनः घटे नेतुं न शक्यते अतः कपाले विद्यमानं रूपमेव अवयवे विद्यमानं रूपम् अवयविनि अनेन सम्बन्धेन आनेतुं शक्यते अन्यत्र पुनः न भवति इदानीम् अवयवे कपाले विद्यमानं रूपं पुनः कपाले नेतुं न शक्यते स्वसमवायि समवेतद्रव्यत्वमित्युक्तत्वात् पुनः घटे एव नीयते अतः एवं रूपेण तत्र तत्र अनिष्टस्य वारणं कर्तुं शक्यते एवञ्च इष्टं किं संख्यायाः बोधः सर्वत्र संख्यायाः बोधः अबाधितः लोके तथा प्रतीतिरस्ति तदङ्गीकारे किञ्चित् बाधकं नास्ति अन्यद्यद् बाधकं रूपे रूपोत्पत्तिः स्यात् इत्यादि तत्तु परिहृतमेव अस्ति अतः तत्रापि श्रमः नास्ति एवञ्च समवायकारणत्वं द्रव्यस्यैव इति यः सिद्धान्तः सः भग्नो भवति इति चेत् भवतु कश्रमः समवायकारणत्वं द्रव्यस्यैव इति कः आग्रहः कः अपेक्षा नास्ति संख्या तत्र गुणेऽपि उत्पद्यते इत्यङ्गीक्रियते चेदपि श्रमः नास्ति इत्येवं नैयायिकरीत्या मया उक्तं गुणे गुणः अङ्गीकर्तुं न शक्यते इत्यादि किञ्चित् नास्ति इदानीम् अपरमपि मीमांसारीत्या उच्यते इदं तूष्णीमुच्यते तत्र स्वारस्यं नास्ति क्रमः कालः इत्यादि पदार्थगुणः इत्युच्यते इति एवम् अभिप्रेत्य उच्यते क्रमः इति पदार्थगुणः अयं यः क्रमः सः क्रियायां स्वीक्रियते अयं क्रमः पदार्थस्य गुणः वस्तुतः तत्र गुणत्वम् अन्यादृशमस्ति नैयायिकोक्तरीत्या गुणत्वं न तत्र गुणः नाम मुख्यः प्रधानभूतः गुणभूतः इत्युच्यते तादृशः गुणः अस्तु क्रमः इति पदार्थस्य गुणः अस्ति परन्तु सः क्रियायामपि स्वीक्रियते क्रमरूपगुणः क्रियायामपि स्वीक्रियते तर्हि द्रव्ये एव गुणः इति निर्बन्धो नास्ति इदं शिष्टाकोपाधिकरणे अस्माभिः दृष्टं क्रमस्य पदार्थगुणत्वात् दुर्बलस्मृतिप्राप्त आचमन बाधकत्वं न भवति प्रबलक्रमश्रुत्युक्तस्य क्रमस्य बाधकत्वं न भवति गुणत्वादित्येवं तर्हि सः यः क्रमरूपगुणः सः क्रियायामपि दृष्टः वर्तते इति कृत्वा गुणे गुणः स्वीकर्तुं नाम द्रव्ये एव गुणः इति निर्बन्धो नास्ति संख्यारूपगुणः अन्यत्र सर्वत्रापि स्वीक्रियते पृथक्त्वमपि वक्तुं शक्यते रूपं रसात् पृथक् इति अबाधितव्यवहारः अस्ति तस्मात् तादृशव्यवहारस्य सद्भावात् अत्र गुणे गुणः स्वीकर्तुं शक्यते एव अतः इदानीम् अलौकिकः यः धर्मः इच्छारूपः सः शब्दरूपे गुणे अङ्गीक्रियते चेत् श्रमः नास्ति इत्येवम् अतः शब्दः कश्चन गुणः शब्दरूपे गुणे अलौकिकधर्मः इच्छारूपः सोऽपि तत्र गुणान्तरं वर्तते इत्यङ्गीकर्तुं शक्यते एव इत्येवम् गुणे गुण अनङ्गीकारस्य निर्युक्तिकत्वेन अश्रद्धेयत्वात् अत्र काचन युक्तिर्नास्ति
द्रव्ये एव गुणः स्वीक्रियते, गुणे गुणः न स्वीक्रियते इत्यत्र युक्तिर्नास्ति। तत्र बाधकं किञ्चित् उच्यते, रूपे रूपान्तरोत्पत्तिः स्यात्, तत् सर्वं परिहर्तुं शक्यते। ये लौकिकाः व्यवहाराः तेऽपि स्पष्टतया उपपादिताः भवन्ति, अतः अत्र श्रद्धेयत्वं नास्ति इत्येवम्। श्रद्धेयत्वेऽपि वा शब्दस्य द्रव्यत्वोपपत्तेः। इदानीं गुणे गुणः अङ्गीकर्तुं शक्यते इति पूर्वमुक्तं, परन्तु तुल्ययुक्त्या सर्वेषु पदार्थेषु गुणस्य मया सङ्ख्यामादाय उक्तं, यदि एवं स्वीक्रियते तर्हि अभावादिष्वपि तत्र सङ्ख्या ग्राह्या स्यात्। अयमेकः अभावः इत्येवं सामान्यतः तत्रापि अभावेपि अस्ति सङ्ख्यायाः व्यवहारः। नित्यैकक्रियारहितः इति व्यवहारः अस्ति। तादृशनित्यैकक्रियारहितः अभावः इत्यत्र एकशब्दप्रयोगः क्रियते इति कृत्वा अभावेपि एकत्वम् अवश्यम् अङ्गीकार्यं स्यात्। अस्तु, अङ्गीक्रियतां कश्चमः इति चेत् अभावस्यापि समवायित्वम् आपद्येत, गुणसमवायित्वम् आपद्येत। भवतु कश्चमः इति चेत् तत्र सम्बन्धः समवाय अनियोगित्वं यत्र वर्तते, जात्यतिरिक्तसमवायानियोगित्वं यत्र वर्तते, तत्र जातिः स्वीकर्तुं शक्यते इति कश्चन नियमः। जात्यतिरिक्तसमवाय अनुयोगित्वं यत्र वर्तते तत्र जातिः अङ्गीक्रियते। इदानीं द्रव्यस्य पश्यन्तु, जात्यतिरिक्तः गुणः तत् समवायित्वम् अस्ति इत्येवम्। अस्तु, जात्यतिरिक्त जातिम् अनादाय समवाय अनियोगित्वं वा समवायप्रतियोगित्वं वा यत्र यत्र वर्तते तत्र सर्वत्र जातिः स्वीकर्तुं शक्यते। गुणे चिन्तयामश्चेत् समवायप्रतियोगित्वम् अस्ति, क्रियायां समवायप्रतियोगित्वम् अस्ति, अतः तत्र सर्वत्र जातिः स्वीक्रियते। इदानीं द्रव्ये यथा समवाय अनियोगित्वम् अस्ति, तद्वद् अभावेपि समवायानियोगित्वम् आगतम्, तर्हि अभावेपि काचन जातिः सिद्ध्येत, अभावस्यापि सत्ताजातिः स्यात्। काचन जातिः अभावेपि अभावत्व जातिः कल्पयितुं शक्यते, सत्ताजातिरपि स्यात्, तथा तु व्यवहारो नास्ति, अभावः सन् इत्यादि व्यवहारो नास्ति, नवीनतार्किकाणामपि नास्ति। तस्मात् भावेषु सर्वत्र सत्त्वं कल्प्यते चेदपि नवीनैः अभावे सत्त्वमिति नोच्यते। किञ्च मीमांसकानामपि एवं नेष्यते, अभावे जात्यङ्गीकारः मीमांसकानां नेष्यते इति कृत्वा यदि गुणे गुणः अङ्गीक्रियेत तर्हि तुल्यया युक्त्या अन्यत्राप्यङ्गीकर्तव्यं स्यात्। तथा सति अभावे अपि सङ्ख्यादिकं स्यात्, तथा सति किमापद्येत, अभावेपि जात्यङ्गीकारः स्यात्। इदं तु मीमांसकानाम् अत्यन्तं नेष्टम्। अभावः सत्त्वेन न प्रतीयते इत्येव सामान्यतः मीमांसा श्लोकवार्तिकादौ तथा दृश्यते। एतत् उपपादनार्थं, नाम यत् अभावस्य जात्यादिकं नेष्यते, जातिमत्वं नेष्यते इत्यादि यदस्ति तदुपपादनार्थं तत्र सङ्ख्या इत्यादिकं नास्ति इत्येव ग्राह्यम्। तथा सति क्वचित् भाक्तः व्यवहारः कर्तव्यः एव आपद्यते, अभावे नित्यैकक्रियाराहित्यम् इत्यत्र एकत्वव्यवहारः भाक्तः इति वक्तव्यं भवति। तथा सति अन्यत्रापि सर्वत्र भाक्तः एव भवतु, द्रव्ये एव गुणः इति भवतु। तथा सति समवायकारणत्वं द्रव्यस्यैव इत्यादि सर्वापि युक्तिः, नैयायिकानां रीतिः युक्ता भवति इत्येवं यदि उच्यते। श्रद्धेयत्वेऽपि वा सर्वत्र अङ्गीकर्तुं न शक्यते, तद् श्रमः अस्ति इति यदि उच्यते, तथापि अत्र अस्माकं श्रमः नास्ति। शब्दस्य द्रव्यत्वोपपत्तेः अस्मत् सिद्धान्ते शब्दः द्रव्यमस्ति, विभु द्रव्यं वर्तते। शब्दः एकः एव अकारः विभुरूपेण सर्वत्र व्याप्तः अस्ति, तत्तध्वनिसद्भावे तु सः अभिव्यक्तः सन् श्रवणेन्द्रियेण गृह्यते इत्येवं सिद्धान्तः अस्ति। अतः शब्दस्य द्रव्यत्वाङ्गीकारः वर्तते। तादृशद्रव्यरूपे शब्दे इच्छारूपः गुणः स्वीकर्तुं शक्यते। अलौकिकः धर्मः इच्छारूपः,
अलौकिकः धर्मः क्व वर्तते? लिङ्गादिषु शब्देषु वर्तते। लिङ्गादिशब्दास्तावत् द्रव्यभूताः। तर्हि द्रव्ये द्रव्यरूपे शब्दे अलौकिकधर्मरूप इच्छाविशेषः गुणविशेषः स्वीक्रियते चेत् का अनुपपत्तिरस्ति? द्रव्ये गुणः स्वीकर्तुं शक्यते एव इति। अतः शब्दस्य द्रव्यत्वम् अङ्गीकृत्य शब्दस्य द्रव्यत्वम् अस्माभिर्यत् साधितमस्ति तदनुसारेण मया शब्दे तत् कल्पयितुं बाधकमेव किञ्चित् नास्ति इत्येवम्। पुनः इदानीं बाधकं वर्तते किमिति चेत् शब्दः कीदृशः वर्तते? नित्यः वर्तते तादृश अत्र अङ्गीक्रियमाणा इच्छापि कीदृशी अपेक्षते? नित्य इच्छा इति वक्तव्यं स्यात्। सामान्यतः नित्य इच्छा इति स्वीकर्तव्यं स्यात्। किमर्थं? शब्दस्य नित्यत्वात् अलौकिकधर्मस्यापि नित्यत्वमिति पूर्वमुक्तमासीत्। तत्र हेतुर्न भवति इति अस्माभिः दृष्टमासीत्। अस्तु, सामान्यतः युक्तिः उक्ता आसीत्। तर्हि इयम् इच्छा नित्या इत्येवं ग्राह्यम्। अनित्यत्वे उत्पादकं किं नाशकं किम् इत्यादि बहु किञ्चित् आलोचनीयं भवति। तदपेक्षया नित्यत्वाङ्गीकारः युक्तः। अतः नित्यभूते शब्दे नित्यभूता इच्छा काचन वर्तते इत्येवं वक्तव्यं भवति। इदं तु लोके न दृष्टं। लोके यथा लोके दृष्टं तथैव अस्माभिः कल्पयितुं शक्यते। लोके तु अनित्यभूता इच्छा प्रवर्तिका आसीत्। अनित्यभूता इच्छा तात्पर्यग्राहिका नाम तात्पर्यरूपा आसीत्। तस्मात् पदात् अयमर्थो बोद्धव्यः इत्यत्र अनित्यरूपिणी इच्छा आसीत्। अनन्तरं गवानयने शिष्यः प्रवर्तताम् इत्येवं, घटानयने शिष्यः प्रवर्तताम् इत्येवं रूपेण प्रवर्तनायाः अपि इच्छारूपायाः अनित्यत्वमेव तत्र दृष्टमस्ति। तर्हि यथा लोके दृष्टं तथा कल्पनीयं भवति। अतः शब्दे कल्प्यमानः यः अलौकिकः धर्मः सः अनित्यः स्यात्। अनित्ये सति महत् गौरवं भवति। उत्पादकं किं नाशकं किम् इत्यादि बहु किञ्चित् निरूपणीयं भवति किल इति उच्यते। जीवातिरिक्त ईश्वरे नित्येच्छाङ्गीकारवत् वैदिकशब्देपि नित्येच्छाङ्गीकारे बाधकाभावात् इति अतः एवम् उक्तं। जीवातिरिक्त ईश्वरे, जीवं त्यक्त्वा अन्यः कश्चन ईश्वरः वर्तते, तादृश ईश्वरः कल्प्यमानः अस्ति। जीवस्तु प्रत्यक्षतः अनुभूयते, स्मदात्मा मानसबोधविषयः वर्तते। ईश्वरस्तु कल्प्यमानः अस्ति। अतः कल्प्यमाने ईश्वरे नित्येच्छा यथा युष्माभिः स्वीक्रियते तद्वद् वैदिकशब्देपि नित्येच्छा स्वीकर्तुं शक्यते। बाधकं किञ्चित् नास्ति। बाधकं किं स्यात्? भवदुक्तरीत्या यथा लोके अस्ति तथैव कल्पनीयम् इति भवद्भिरुक्तुं शक्यते। परन्तु अयं न्यायः सर्वत्र न स्वीक्रियते किल। यथा लोके तथा कल्पनम् इत्यदि उच्यते। लोके ईश्वरस्य कल्पनं वा ईश्वरीय इच्छायाः कृतेर्वा कल्पनं वा किमर्थम् इति चेत् अङ्कुरादीनाम् उत्पादकं किञ्चिदस्ति। घटस्थले कुलालस्य कृतिः अस्ति, अङ्कुरादीनामपि काचन कृतिरपेक्षते इत्येवं रीत्या स्वीकरणमस्ति किल। तर्हि दृष्टान्ते कुलालस्थले अनित्याकृतिरस्ति इति कृत्वा अङ्कुरादिषु स्थलेष्वपि अनित्याकृतिरित्येव स्वीक्रियते वा? स्वीक्रियते। अस्तु, आधुनिकसङ्केतस्थले अस्य पुरुषस्य अस्य बालकस्य शिशोः एवं संज्ञा भवतु, अयं बालकः अयं शिशुः एतादृशसंज्ञया इतः ऊर्ध्वं व्यवहर्तव्यः इत्येवं रूपेण पितुः इच्छा तत्र दृष्टा अस्ति इति कृत्वा अनादिशब्दानाम् अनादिशब्दाः ये वर्तन्ते, घटादिशब्दाः, तेषामपि ईश्वरीय इच्छा एव तत्र सम्बन्ध घटके भूत इत्येवं यत् कल्पनमस्ति। ईश्वरीय इच्छा एव शक्तिः इति नैयायिकानां यत् कल्पनमस्ति, तत्रापि इदानीं लोके चिन्तयामः अनित्य इच्छा, तस्य पितुः इच्छा या अस्ति सा अनित्य इच्छा अस्ति। अनित्य इच्छया शब्दस्य अर्थेन सह सम्बन्धः नीयते। तद्वदत्रापि अनादिशब्दानामपि अनित्य इच्छया एव भवतु इत्यपि स्यात् चेदपि तैः किं स्वीक्रियते? नित्यत्वम् अङ्गीक्रियते न वा? लोके यथा अस्ति तद्विरुद्धं स्वीक्रियते न वा? तद्वदत्रापि स्वीकुर्वन्तु इत्येवम्। किञ्च मीमांसकैरपि
तत्र आप्तत्वम् अन्यादृशमेव दृष्टमस्ति। यतैः इदानीं शब्देपि आप्तत्वम् उच्यते नाम लोके न क्लिप्तमस्ति। अतः एतैः वैदिकसाधारण्येन अन्यथा निरूपणीयं भवति इत्यादि सर्वम् ईषत् यथा स्वमते श्रमः भवति चेत् अन्यथा निरूपणं कुर्वन्ति एव। अतः तत्र नित्येच्छाङ्गीकारे किञ्चित् बाधकं नास्त्येव। यथा लोके अस्ति तथैव कल्पनीयम् इत्यादि नास्ति। उपपत्तिः यथा भवति, यथा दोषरहिततया उपपत्तिर्भवति तथा कल्पनीयं भवति। ईश्वरे तु नित्येच्छाङ्गीकारे एव दोष अनुपपत्तिरस्ति, अन्यथा महान् तत्र श्रमः अनुभूयते इति कृत्वा। किञ्च धर्मिग्राहकप्रमाणेन तत्र एवं सर्वम् उन्नयनं कर्तुं शक्यते। तद्वदत्रापि अलौकिके धर्मेपि अङ्गीकर्तुं शक्यते इत्यभिप्रायः। इति एवं जीवातिरिक्त ईश्वरे नित्येच्छाङ्गीकारवत् वैदिकशब्देपि नित्येच्छाङ्गीकारे बाधकाभावात् इत्येवं। बाधकं किञ्चित् नास्ति। बाधकं भवति चेत् यथा लोके दृष्टं तथैव कल्पनीयं। यत् कल्पनं कर्तव्यं, यस्य कल्पनं क्रियते तद् लोकक्लुप्तापेक्षया लोकक्लुप्तधर्मापेक्षया वैलक्षण्यं तत्र न कर्तव्यमित्येवं किञ्चित् बाधकं स्यात्। तथा तु सर्वैः स्वमतभङ्गः भवति चेत् तत् त्यज्यते एव ईश्वरीयेच्छाया। तद् बहुत्र क्रियते एव, मीमांसकैरपि अनेकत्र क्रियते। तस्मात् इदं बाधकं न भवति इति एकया रीत्या मया उक्तं। किमिति नित्येच्छ अङ्गीकार इति मुख्यम् इति स्वीकृत्य विचारः कृतः। इतोपि तत्र स्वारस्यमस्ति। जीवातिरिक्तेश्वरे इत्यत्र स्वारस्यमस्ति। किम् इति चेत् शब्दस्य द्रव्यत्वं स्वीकृतं सत्यं, परन्तु इच्छा क्व भवति इति चेत् आत्मन्येव भवति। इच्छा आत्मन्येव सामान्यतः भवितुमर्हति। इदानीं सामान्यतः आत्मत्वं नाम किम् इति चेत् ज्ञाननिरूपित समवायिकारणतावच्छेदक धर्मवत्वम् इति उच्यते। ज्ञानादिनिरूपित समवायिकारणतावच्छेदक धर्मवत्वम्। अत्र कार्यकुक्षौ प्रविष्टं यत् ज्ञानं तद् अनित्यं ज्ञानं भवति। तर्हि अनित्यज्ञाननिरूपित समवायिकारणता जीवेष्वेव अस्ति। तदवच्छेदकधर्मः अन्यून अनतिप्रसक्तः धर्मः आत्मत्वरूपधर्मः जीवे एव अस्ति। अस्ति आत्मत्वं नाम किम् इति चेत् ज्ञानसमवायिकारणतावच्छेदकतया सिद्धः कश्चन धर्मविशेषः जातिः इत्यपि वक्तुं शक्यते। आत्मत्वं जातिः। इदञ्च आत्मत्वं को वर्तते इति चेत् यत्र कार्यं ज्ञानमस्ति तत्रैव अस्माभिः स्वीक्रियते। अनुरोधेन इदम् उन्नयम्। आत्मत्वजातिः आत्मत्वं प्रत्यक्षीकर्तुं शक्येत, तद् जातित्वस्य न भवति। किमर्थमिति चेत् अयमात्मा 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 इति अनेकेषाम् आत्मनां प्रत्यक्षम् अस्माकं न भवति। अस्मदात्मनः एव प्रत्यक्षं भवति, अन्येषाम् आत्मनः प्रत्यक्षं न भवति इति कृत्वा अयमेकः आत्मा अयमपरः आत्मा इत्येवं वक्तुं न शक्यते। अनुगतप्रतीतिर्वक्तुं न शक्यते। अतः तत्र आत्मत्वजातिः ईषद् युक्त्यन्तरेण साधनीया भवति। कथं साध्यते? ज्ञानसमवायिकारणतावच्छेदकतया सिद्ध्यमानः धर्मः जातिः आत्मत्वजातिः इत्येवं स्वीकार्यम्। समवायिकारणतावच्छेदकम् असतिबाधके जातिरेव भवति इति कृत्वा आत्मत्वस्य जातित्वं साधयितुं शक्यते। तर्हि इदं समवायिकारणत्वं को वर्तते इति चेत् यत्र कार्यं ज्ञानं भवति तत्रैव भवति। कार्यं ज्ञानं को भवति? जीवेष्वेव भवति। ईश्वरे कार्यं ज्ञानं नास्ति, नाम उत्पत्स्यमानं ज्ञानं नास्ति। अतः कार्यभूतं ज्ञानम् उत्पत्स्यमानं ज्ञानं नाम जन्यं ज्ञानं जीवे एव वर्तते इति कृत्वा तदीयसमवायिकारणता तन्निरूपित तादृशजन्यज्ञाननिरूपितसमवायिकारणता अथवा ज्ञाननिरूपितसमवायिकारणता जीवे एव भवति इति वक्तव्यम्। तथा सति जीवे एव कारणता अस्ति चेत् तदन्यून अनतिप्रसक्तः धर्मः तदपि किमपेक्षते? जीवे एव अपेक्षते, आत्मत्वरूपधर्मः। यदि आत्मत्वम् ईश्वरेऽप्यङ्गीक्रियेत
तर्हि तत्र समवायिकारणत्वं नास्ति, तथापि आत्मत्वरूपधर्मः अस्ति इति कृत्वा किं स्यात्? अतिप्रसक्तिः स्यात्। अवच्छेदकधर्मः अवच्छेद्य धर्मापेक्षया अतिप्रसक्तः स्यात्। तादृश अवच्छेद्यभूतं यत् कारणत्वं तदभावाधिकरणे ईश्वरेपि ज्ञानसमवायिकारणत्वाभावाधिकरणे ईश्वरेपि किं स्यात्? आत्मत्वं स्यादिति कृत्वा आत्मत्वं समवायिकारणत्वापेक्षया अतिप्रसक्तः धर्मः स्यात्। अस्तु का गतिः इति चेत् एवं न स्वीक्रियते। अवच्छेदकत्वं स्वरूपसम्बन्धरूपम् अवच्छेदकत्वं वा अनतिरिक्तवृत्तित्वरूपम् अवच्छेदकत्वं वा स्वीक्रियते सामान्यतः न्यायग्रन्थे। स्वरूपसम्बन्धरूपम् अवच्छेदकत्वमपि तत्र अन्यून अनतिप्रसक्तधर्मस्यैव भवति। यदि अनतिरिक्तवृत्तित्वरूपम् अवच्छेदकत्वं स्वीक्रियते चेत् तदपि व्याप्यस्यैव वक्तुं शक्यते। अतिरिक्तवृत्तित्वं यत्र नास्ति अनतिरिक्तवृत्तित्वम् अस्ति इत्यस्य अनतिरिक्तवृत्तित्वं नाम किं? सामान्यतः व्याप्यत्वम्। अवच्छेदकं व्याप्यं भवति, अवच्छेद्यं व्यापकं भवति सामान्यतः। तादृशम् अनतिरिक्तवृत्तित्वरूपम् अवच्छेदकत्वं व्याप्यस्यैव वक्तुं शक्यते। प्रकृते इदानीं कारणत्वाभावाधिकरणे अतिरिक्तपदार्थे कारणत्वं यत्र नास्ति तत्रापि ईश्वरे आत्मत्वं यदि स्वीक्रियेत तर्हि किं स्यात्? अतिरिक्तवृत्तित्वं स्यात्। कस्य? आत्मत्वस्य कारणतापेक्षया। तस्मात् तादृश अतिप्रसक्तिवारणार्थम् आत्मत्वं क्व ग्राह्यं? जीवेष्वेव ग्राह्यम्। जीवेष्वेव ग्राह्यमिति सिद्धम्। अतः ज्ञानसमवायिकारणतावच्छेदकतया सिद्धं यद् आत्मत्वं जातिः तज्जीवेष्वेव वर्तते, ईश्वरे अङ्गीकर्तुं न शक्यते इत्येवम्। सम्यगस्ति। इदं सर्वं मया इदानीं किमर्थम् उच्यमानमस्ति चेत् इदानीम् अत्र प्रश्नः एवं कर्तव्यः। श्रद्धेयत्वेपि वा शब्दस्य द्रव्यत्वोपपत्तेः इति निरूपितम्। शब्दस्य मया द्रव्यत्वं स्वीक्रियते, अतः द्रव्ये इच्छा स्वीकर्तुं शक्यते इति निरूपितम्। तत्र एवं प्रश्नः भवति, भोः इच्छा इति आत्मगुणः अस्ति, इच्छा इति आत्मनः विशेषगुणः, शब्दस्तु आत्मा नास्ति, अतः कथम् अनात्मनि शब्दे आत्मत्वजातिशून्ये शब्दे भवता इच्छारूप आत्मनः विशेषगुणः स्वीकर्तुं शक्यते? यदि अन्यत्रापि युष्माभिः स्वीक्रियेत तस्य विशेषगुणत्वादीनां भङ्गः स्यात् किल इत्येवं रीत्या। तत्र विशेषगुणत्वादिभङ्ग इति अत्र ग्रन्थे नास्ति, परन्तु अनात्मनि शब्दे कथं तत्र इच्छा स्वीकर्तुं शक्यते? भवता शब्दस्य द्रव्यत्वं तु स्वीकृतं, परन्तु द्रव्यत्वं स्वीकुर्वन्तु तत्र विवादो नास्ति, परन्तु द्रव्यभूतेपि आत्मन्येव इच्छा दृष्टा अस्ति। अत्र अनात्मनि शब्दे, शब्दः आत्मा नास्ति, अनात्मनि शब्दे कथम् इच्छा स्वीकर्तुं शक्यते? अचेतने शब्दे कथम् इच्छा स्वीकर्तुं शक्यते? चेतने एव ग्राह्यं किल। चैतन्यं नाम तादृश आत्मत्व समानाधिकरणः भ्रमः एवं वक्तव्यं भवति। तर्हि अत्र शब्दस्य तथा नास्ति, अनात्मनि शब्दे कथं युष्माभिः एतत् स्वीकर्तुं शक्यते, इच्छा स्वीकर्तुं शक्यते इत्येतदर्थम् अग्रे उक्तं जीवातिरिक्त ईश्वरे नित्येच्छाङ्गीकारवत्। आत्मा शब्दस्य अर्थः कः? जीवः इति। आत्मा शब्दस्य अर्थः जीवः। किमर्थम् एवमुच्यते इति पूर्वं मया निरूपितं। ज्ञानसमवायिकारणतावच्छेदकतया सिद्धम् आत्मत्वं तज्जीवे एव वर्तते, ईश्वरेपि यदि स्वीक्रियेत तर्हि आत्मत्वं कारणतापेक्ष अतिरिक्तवृत्ति भवति इति कृत्वा अवच्छेदकं वक्तुं न शक्यते। अतः तादृशज्ञानसमवायिकारणतावच्छेदकम् आत्मत्वं जीवे एव अङ्गीकार्यं, तर्हि धर्मिग्राहकप्रमाणेन तस्य जीवमात्रवृत्तित्वम् अङ्गीकर्तुं शक्यते। तर्हि ईश्वरः कल्प्यमानः आत्मत्वरहितः एव वक्तव्यः, आत्मत्वरहितः एव वक्तव्यः भवति। अतः एव एवं पङ्क्तिर्लिखिता जीवातिरिक्त ईश्वरे इति। तत्र आत्मापेक्षे भिन्नः अस्ति ईश्वरः, जीवापेक्षे भिन्नः। आत्मत्वं जीवे स्वीक्रियते, ईश्वरे तु नास्ति। अतः तत्र अनात्मनि ईश्वरे यथा नित्येच्छा युष्माभिः स्वीक्रियते
तद्वद्वैदिकशब्देऽपि स्वीकुर्वन्तु इत्येवं सम्यगस्ति। आत्मभिन्ने ईश्वरे जीवभिन्ने ईश्वरे यथा नित्येच्छा युष्माभिः स्वीक्रियते तद्वत् अनात्मनि शब्देऽपि नित्येच्छाङ्गीकारे बाधकं किञ्चित् नास्तीत्यपि इयं पङ्क्तिर्व्याख्यातुं शक्यते। परन्तु एवमपि इति न, एवमेव इयं पङ्क्तिर्व्याख्येय, यतोहि अग्रे गत्वा आत्मनिष्ठत्वव्याप्यत्वमेव आग्रहः। ईश्वरे आत्मत्वाङ्गीकारे मानं वर्तते, लिङ् शब्दे तु आत्मत्वाङ्गीकारे मानं नास्ति इत्यग्रे वदति। तर्हि तत्र ईश्वरे यथा आत्मत्वाङ्गीकारे मानमस्ति इत्यादि यत् प्रदर्शनमस्ति, तर्हि ततः पूर्वं या पङ्क्तिरस्ति तत्र ईश्वरे आत्मत्वं नास्ति इत्यभिप्रायेण पङ्क्तिर्नेया अस्ति। तथा अतः मया ज्ञानसमवायकारणतावच्छेदकतया आत्मत्वम् इत्यादि पक्षः निरूपितः। इत्येवं निरूपणं कृत्वा तत्र आत्मा तत्र ईश्वरस्य आत्मत्वं नास्ति, तत्रापि यथा नित्येच्छा अङ्गीकृतः तद्वत् शब्दस्य आत्मत्वाभावेऽपि इच्छा अङ्गीकर्तुं शक्यते इत्येवं रूपेणापि इयं पङ्क्तिर्नेतुं शक्यते। सम्यक्। अतः पूर्वं तावत् लौकिके यथा दृष्टं तथैव कल्पनीयं भवति। शब्दस्तु भवता नित्यः, तर्हि अत्र इच्छायाः अपि शब्दवृत्तिन्याः इच्छायाः अपि नित्यत्वम् अङ्गीकार्यम्। इदं तु लोकविरुद्धं किल, लोके यथा दृष्टं तथैव कल्पनं कर्तव्यमिति चेत् इत्येवं रूपेण प्रश्नमुद्भाव्य अग्रे समाधानं। तत्रापि यथा युष्माभिः ईश्वरे नित्येच्छा स्वीक्रियते, लोके यथा अस्ति तत् त्यक्त्वा ईषदन्यथा निरूपणं क्रियते, तत्रापि मया कर्तुं शक्यते इति एवं। द्वितीयं, न अत्र शब्दस्य चैतन्यं नास्ति, अतः तत्र इच्छा कथं स्वीकर्तुं शक्यते इत्येवं प्रश्नः। अतः तदर्थं जीवातिरिक्त ईश्वरे इत्येवम् आत्मत्वं तावत् जीवस्यैव, ईश्वरस्य आत्मत्वं नास्ति इति कृत्वा तत्र यथा अनात्मन्यपि ईश्वरे इच्छा स्वीक्रियते तद्वत् अनात्मन्यपि शब्दे इच्छा स्वीकर्तुं शक्यते इत्येवं परतया अयं ग्रन्थः नेयः। इत्येवं जीवातिरिक्तेश्वरे इत्यस्य द्वेधा व्याख्यानं दृष्टम्। अग्रे व्याख्या वर्तते, अग्रिमकक्षायां भवतु। नमस्कारः।